इदानीं भवती किञ्चित् सम्पादितवती, किमपि चेञ्ज् कृतवती, तद् कथं प्रेषणीयम् इति उपदिशामि, अस्तु वा? आम् एकक्षणम्. आम् हा अस्तु, इदानीम् अधः दक्षिणपार्श्वे गिट् हब् गिट् वन् इति लिखितमस्ति. हा, गिट् वन् इत्यस्य उपरि नुदतु. समीचीनं, तत्र नुदनीयम्. इदानीं भवत्याः नाम तथा ईमेल् अड्रेस् टैप् करोतु. यूस् फार् आल् रेपासिटरीस् इति नुदतु. तद् न समीचीनम्. इदानीं स्टेज् आल् इति उपरि दक्षिणपार्श्वे दृश्यते, नुदतु. कमिट् मेसेज् इति अधः दृश्यते, उपरि उपरि उपरि. फस्ट् करेक्षन् इति लिखतु अथवा प्रथमशोधनम् इति लिखतु यदिच्छति. कमिट् टु कण्टेण्ट्, तद् नुदतु. इदानीम् अधः पुष् वन् इति आगतम्, अधः इतोपि अधः गिट्हब् तः वामपार्श्वे, गिट्हब्तः वामपार्श्वे. तत्र तस्य उपरि नुदतु. इदानीं भवत्याः गिट्हब् यूसर् नेम् अस्ति खलु, अस्तु, पेस्ट् कर्तुं न शक्नोति इत्येव समस्या. तर्हि अस्तु, एतत् त्यजामः, एतत् कार्यं न करोति, अन्यं विकल्पं पश्यामः, केन्सल् इति करोतु. अस्तु, इदानीं फैल् एक्स्प्लोरर् उद्घाटितमस्ति खलु, तत्र गच्छतु. फैल् एक्स्प्लोरर् अधः अधः सम्पूर्णतया सूचीम् अधः नयतु, तत्र न, सम्पूर्णतया सूचीम् अधः नयतु. विण्डोस् एक्स्प्लोरर् इति अस्ति खलु, आं, तत् तत्र नयतु. अस्तु, अत्र तस्मिन् प्रविशतु, अन्तः प्रविशतु. अत्र रैट् क्लिक् करोतु, ओपन् इन् टर्म् न न शो मोर् आप्षन्स् इति करोतु. गिट् डाश् हियर् इति करोतु. अस्तु, इदानीम् अहं भवत्यै एकं कमेण्ट् प्रेषयामि, तदत्र पेस्ट् करोतु. एतत् डाटं द्वारा कर्तुं न शक्यते इति ज्ञायते भवत्याः सङ्गणके, अतः अन्यं विकल्पं प्रेषयामि. अस्तु. क्षणम्. एकं निमिषम्. अन्ते गिट् पुष् इति प्रेषितं खलु, आगतम् अधः अधः. तत् कापि करोतु, कापि कृत्वा तत्र क्षालयतु. अत्रैव स्थापयामि. तत्र पेस्ट् करोतु, एण्टर् करोतु. प्रतीक्षामहे.
पुनः एंटर करोतु, पश्यामः किं तच्चलति। किमपि न स्पेस् ओ स्पेस् एव। कंट्रोल सी इति करोतु। कृतवती अस्तु इदानीं किमपि प्रेषयामि, तत् टैप् तत्र पेस्ट् करोतु। गिट् स्टेटस्। एंटर करोमि। एंटर करोतु। अस्तु अप एरो द्विवारं नुदतु कीबोर्ड् मध्ये। इतोपि एकवारम् एण्टर्। किमर्थम् ओहोहो आगतम्। अस्तु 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 सैन् इन् न टोकन् इति करोतु, टोकन् इति करोतु। अत्र पेस्ट् करोतु किं तद् जि एच् पि इत्यादिकम्। एतत्तु गिट् स्टेटस् न टोकन् आसीत् खलु जि एच् पि अण्डर् स्कोर् इत्यादिकम्। क्षणम्। आम् तद् कापि करोतु, तत्र पेस्ट् करोतु। वा सैनिङ्ग्। अस्तु इदानीं टर्मिनल् दर्शयतु। समीचीनम्। अस्तु सफलं जातम्। इदानीम् आटम् इत्यत्र गच्छतु। अस्तु अधुना इतोपि किमपि परिवर्तनं कृत्वा पश्यामः। इदानीमपि पुष्पन् इति दर्शयति, तत् कथं? पुष्पन् इत्यस्य उपरि नुदतु पश्यामः इदानीं। ओ अत्रापि पृच्छ न कार्यं करोतु, केन्सल् इति करोतु, चिन्ता नास्ति। अस्तु भवतु नाम तद्गतं समीचीनम्। ऐटम् सम्पूर्णतया पिधाय पुनरुद्घाटयतु। एतद् शो दिस् अनौन्स्मेण्ट् इति अन्चेक् करोतु, अधः शो दिस् अनौन्स्मेण्ट् इति अस्ति। अपि दधातु सन्सेटिङ्ग् ऐटम् इति उपरि। किमपि परिवर्तनं करोतु अधः गत्वा, यथेष्टं करोतु। किमपि न्यू लैन् कुत्रचित् स्थापयतु अधः अधः दृष्ट्वा किमपि करोमि न एवमेव। मास्तु मास्तु अधः गत्वा दृष्ट्वा करोतु, अधः गत्वा सम्पूर्णम्। इतोपि न मास्तु मास्तु गृहं न उद्घाटयतु, अहं वदामि। अधः गच्छतु भवती, इतोपि अधः गच्छतु, इतोपि अधः, इतोपि अधः, इतोपि अधः, इतोपि अधः। तिष्ठतु तिष्ठतु, तत्र ह इति अस्ति, लैन् नम्बर् 168 निष्कासयतु, सेव् करोतु। अस्तु सेव् कण्ट्रोलेस् कण्ट्रोलेस् अथवा फैल् सेव्। तदनन्तरं स्टेज् आल् इति करोतु, तत्र नागच्छति वा स्टेज् आल् इति? किं करोमि? अस्तु एतद् आटं कथञ्चित् भवत्याः सङ्गणके सम्यक् कार्यं न करोति इति दृश्यते। सेव् कृतम्। अस्तु तत्र बेश् गिट् बेश् इत्यत्र गच्छतु। समीचीनम्। अत्र गिट् कमिट् एम् सम् मेसेज् इति प्रेषितं खलु,
तद् पेस्ट् करोतु टेलिग्राम् द्वारा यत् प्रेषितम्। हा गिट् कमिट् इत्यादिकम् उपरि केवलमेतत्। हा केवलं तत् अत्रैव पेस्ट् करोमि। पेस्ट् करोतु, पेस्ट् करोतु, एण्टर्। समीचीनम्। इदानीं पुनः अप् एरो द्विवारं नुदतु। हा एण्टर् करोतु। हा वा समीचीनम्, एतावत् सम्यगस्ति। इदानीं क्रोम् इत्यस्मिन् गच्छतु। अस्तु, इदानीं न तस्मात् पूर्वं क्षम्यतां, टेलिग्राम् द्वारा इतोपि एकं प्रेषयामि, तद् नुदतु क्षणं। तत्र गच्छतु। हा समीचीनम्, एतत् मेक्सिमैस् करोतु। अस्तु, काण्ट्रिब्यूट् इति करोतु, किञ्चित् अधः अस्ति, अधः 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 दक्षिणपार्श्वे न, सम्पूर्णम् अधः न, किञ्चित् उपरि गच्छतु। 1 मिनिट् अगो काण्ट्रिब्यूट्, तस्य काण्ट्रिब्यूट् उपरि नुदतु। ओपन् पुल् रिक्वेस्ट्। अधः गच्छतु, क्रियेट् पुल् रिक्वेस्ट् इति करोतु। ग्रीन् बटन् अस्ति उपरि उपरि। आम् क्रियेट् पुल् रिक्वेस्ट्। करोतु करोतु। समीचीनं, तर्हि एतावत् प्रतिदिनम् एकवारं करणीयं। किं करणीयम् इत्युक्ते, आटम् द्वारा भवती यत्किञ्चित् करेक्ट् करोति, सम्पादनं करोति, तदनन्तरं तत्र सेव् करोति, अस्तु वा। एतत् गिट् बेश् इत्यत्र गत्वा यद् मया प्रेषितं, गिट् कमिट् एम् अप्डेट् इति करोति, तदनन्तरं गिट् पुष् इति करोति, तदनन्तरम् अत्र आगत्य काण्ट्रिब्यूट् इति करोति। अस्तु, इदानीं पुनरेकवारं वदामि, आटम् मध्ये भवती किमपि पुनः गच्छतु, एकवारं दर्शयामि पुनः, आटम् मध्ये गच्छतु, एकं लैन् नम्बर् 169 इति निष्कासयतु, सेव् करोतु, सेव् करोतु। तदनन्तरं गिट् बेश् इत्यत्र गच्छतु, एकवारम् अप्यारो नुदतु, एण्टर् करोतु, द्विवारम् अप्यारो नुदतु, एण्टर् करोतु, टेलिग्राम् इत्यत्र गच्छतु, तत्र देन् गो टु इत्यादिकं लिखितमस्ति, तत्र नुदतु, आं नुदतु, काण्ट्रिब्यूट् इति नुदतु। ओपन् पुल् रिक्वेस्ट्। ओपन् पुल् रिक्वेस्ट्। तावदेव तावदेव, एतावत् भवती करोति चेत् यत्किञ्चित् भवत्याः सङ्गणके करोति तदहं प्राप्स्यामि। अस्तु, भवती दिने कार्यान्ते एकवारम् एतत् एतावत् करोतु, अस्तु वा, तदाहं यत्किञ्चित् भवति परिवर्तयति, तदहं सुखेन लभिष्ये, अन्यत् किमपि करणीयं नास्ति। स्पष्टं खलु, यत्किञ्चित् पूर्वं कृतं, बहु कष्टम् अनुभूतं, तत्सर्वं न भवति, तत् केवलम् आदौ भवत्याः कम्प्यूटर् सेटप् कृते तावदेव, अन्यत् किमपि नास्ति।
स्पष्टं वा? अस्तु एतद् आमां किञ्चित् भवती अधुना दर्शितं, तस्य वीडियो भवत्यै प्रेषयामः, कश्चन सन्देहो भवति चेत् भवती सुखेन द्रष्टुं शक्नोति, अस्तु वा? अस्तु अस्तु, आमां सुखेन भवती कार्यं प्रारभताम्। लघुकार्यं दत्तम् आदौ, प्रक्रिया सम्यक् ज्ञायताम् इति भवती साधनम्। अहं तु किमपि न सम्यक्तया अवगन्तुं शक्नोमि, अधुना तु किञ्चित् किञ्चित् अवगच्छामि, परन्तु पूर्वे यत् किमपि भवति, किं हा भवति न भवति अहं किमपि न अवगन्तुं शक्नोमि। अस्तु अस्तु, इदानीम् अवगतं खलु प्रायेण? आमाम्, एतद् किञ्चित् विशेषरूपेण किमपि अस्ति वा अस्मि, ऐ मीन् एतत् कार्यं विषये? हा, कार्यस्य विषये एवमस्ति, मम ध्येयमस्ति अस्माकं ये ग्रन्थास्सन्ति, विशिष्य कल्पे, वेदे, वेदाङ्गेषु च, तेषाम् उट्टङ्कनं कृत्वा मुक्तरीत्या अन्तर्जाले स्थापनीयम् इति। अस्तु तदर्थं नानाविधग्रन्थाः एतावत् केभ्यश्चन धनं दत्त्वा, केभ्यश्चन स्वयंसेवकरूपेण एवं ग्रन्थानाम् उट्टङ्कनं परिष्कारं कर्तुम् उक्त्वा, परिष्कारं कारयित्वा तान् ताः सञ्चिकाः अन्तर्जाले प्रकाशयामि। इदानीम् उदाहरणार्थं भवती भवत्यै एकं सङ्केतं प्रेषयामि, क्षणं। टेलिग्राम् द्वारा एकं सङ्केतं प्रेषयामि, तत्र उद्घाट्य भवती पश्येत्। दृश्यते वा? पुनः स्क्रीन् शेर् करोतु, अन्यथा न ज्ञायते भवती किं पश्यति। अस्तु हा, उद्घाटनं, एतत् अत्र गच्छामि। हा क्लिक् करोतु। हा पश्यतु, यत्किञ्चित् तत्र आटम् मध्ये वयं क्लिक् कुर्मः, तद् स्वयमेव मम यन्त्रमस्ति, तद् यन्त्रं गृहीत्वा एतद् वेब् पेज् निर्माति, अतः अन्तर्जाले सुखेन गत्वा वयं पठितुं शक्नुमः, अनुष्ठातुं शक्नुमः। अस्तु अत्र सद्यः मम वैष्णवदीक्षा जाता, अतः एतदनुसारेण मया सर्वाणि कर्माणि करणीयानि, अतः विशिष्य मम उपयोगाय, अस्मादृशाणाम् उपयोगाय भवति एषः ग्रन्थः यद्भवत्यै दत्तः परिष्कर्तुम्। अस्तु स्पष्टं वा? अस्तु, तर्हि आमाम् विरमामि, सुखेन भवती कार्यमनुवर्तताम्। आमाम् अस्तु नमस्कारः।